पार्वत्युवाच ॐ नमो देव देवेश परात्पर जगद्गुरो त्वां नमः कुर्वते भक्त्या सुरासुरनराः सदा विधि विष्णु महेन्द्राद्यैः वन्द्यं खलु सदा भवान् नमः करोषि कस्मै त्वं नमस्काराश्रयः किल दृष्ट्वा एतत् कर्म विपुलम् आश्चर्यं प्रतिभाति मे किमे तत् न विजानेऽहं कृपया वद मे प्रभो। भगवान् सर्वधर्मज्ञ व्रतानां व्रतनायकं ब्रूहि मे कृपया शम्भो गुरु माहात्म्यम् उत्तमम्। केन मार्गेण भो स्वामिन् देहि ब्रह्ममयो भवेत् तत्कृपां कुरु मे स्वामिन् नमामि चरणौ तव इति सम्प्रार्थितः शश्वत् महादेवो महेश्वरः आनन्दभरितः स्वान्ते पार्वतीम् इदम् अब्रवीत्। श्रीमहादेव उवाच न वक्तव्यम् इदं देवि रहस्यातिरहस्यकं न कस्यापि पुरा प्रोक्तं त्वत् भक्त्यर्थं वदामि तत्। मम रूपासि देवी त्वम् अतः तत् कथयामि ते लोकोपकारः प्रश्नो न केनापि कृतः पुराः यस्य देवे परा भक्तिः यथा देवे तथा गुरौ तस्य एते कथिता हि अर्थाः प्रकाशन्ते महात्मनः। यः गुरुः सः शिवः प्रोक्तो यः शिवः सः गुरुः स्मृतः विकल्पं यस्तु कुर्वीत स नरो गुरुतल्पगः।